स्त्री स्त्री त्वोतो दत्वा स्त्री त्वा स्त्री स्त्री त्वा स्त्री शशी ईयसी शशी ईयसी स्त्री त्वा स्त्री शशी ईयसी स्त्री शशी ईयसी शशी ईयसी स्त्री स्त्री शशी ईयसी पुंसः पुंसः शशी ईयसी स्त्री स्त्री शशी ईयसी पुंसः शशी ईयसी पुंसः पुंसः शशी ईयसी शशी ईयसी पुंसो भावति भवति पुंसः शशी ईयसी शशी ईयसी पुंसो भावति भवति पुंसः पुंसो भावति वस्यासि वस्यासि भवति पुंसः पुंसो भावति वस्यासि भवति वस्यासि वस्यासि भवति भवति वस्यासि वस्यसीति वस्यासि अदेवत्राद राजसो राजसो देवत्राद राजसाः अदेवत्रादित्यदेवात्राद राजस इत्याराजसाः वियाया विविया जानाति जानाति या विविया जानाति या जानाति जानाति या जानाति जसूरिं जसूरिं जानाति या जानाति जसूरिं जानाति जसूरिं जसूरिं जानाति जानाति जसूरिं विवि जसूरिं जानाति जानाति जसूरिं वि जसूरिं विवि जसूरिं जसूरिं विदृश्यन्तं दृश्यन्तं जसूरिं जसूरिं विदृश्यन्तं विदृश्यन्तं दृश्यन्तं विविदृश्यन्तं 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 विदृश्यन्तं विविदृश्यन्तं दृश्यन्तं विकामिनं कामिनं विदृश्यन्तं दृश्यन्तं विकामिनं विकामिनं कामिनं विविकामिनं कामिनमिति कामिनं देवत्रा क्रोडुते क्रोडुते देवत्रा देवत्रा क्रोडुते मनो मनः क्रोडुते देवत्रा देवत्रा क्रोडुते मनः देवत्रेति देवात्रा क्रोडुते मनो मनः क्रोडुते क्रोडुते मनः मन इति मनः उतखा घोतो तखाने मोने मो घोतो तखाने मः खाने मोने मो खगाने मो अस्तुतोस्तु तो नेमो खगाने मो अस्तुतः नेमो अस्तुतोस्तु तो नेमो अस्तु तप्पुमान् पुमान् अस्तु तो नेमो अस्तु तप्पुमान् अस्तु तप्पुमान् पुमान् अस्तुतोस्तु तप्पुमान् इति पुमान् अस्तुतोस्तु तप्पुमान् इति पुमान् इति पुमान् पुमान् इति ब्रुवे ब्रुव इति पुमान् पुमान् इति ब्रुवे ब्रुव इति ब्रुवे पणिः पणिर्ब्रुव इति ब्रुवे पणिः ब्रुवे पणिः पणिर्ब्रुवे ब्रुवे पणिः पणिरिति पणिः सवैरादेये वैरादेये सवैरादेय इति द्वैरादेये सवैरादेय इत वैरादेय इति द्वैरादेये वैरादेय इत्समः सम इद्वैरादेये वैरादेय इत्समः वैरादेय इति वैरादेये इत्समः सम इदित्समः सम इति समः उतमे एव उतोतमे रपरपन्म उतोतमे रपर मेरपदरपन्मे मेरपद्युवतिर्योवतिरारपन्मे मेरपद्युवतिः अरपद्युवतिर्योवतिरारपदरपद्युवतिर्मा मन्दुषी मन्दुषी युवतिरारपदरपद्युवतिर्मा मन्दुषी युवतिर्मा मन्दुषी मन्दुषी युवतिर्योवतिर्मा मन्दुषी प्रति मन्दुषी युवतिर्योवतिर्मा मन्दुषी प्रति मन्दुषी प्रति मन्दुषी प्रतिश्यामाय श्यामाय प्रति मन्दुषी प्रतिश्यामाय श्यामाय प्रति प्रतिश्यामाय वर्तनिं श्यामाय प्रति प्रतिश्यामाय वर्तनिं श्यामाय वर्तनिं श्यामाय वर्तनिमिति वर्तनिं विरोहिता रोहिता विविरोहिता पुरुमेधाय रोहिता विविरोहिता रोहिता पुरुमेधाय रोहिता पुरुमेधाय येमतुर्येमतुः पुरुमेधाय रोहिता पुरुमेधाय येमतुः पुरुमेधाय येमतुर्येमतुः पुरुमेधाय येमतुर्विप्राय येमतुः पुरुमेधाय येमतुर्विप्राय पुरुमेधायेति पुरुमेधाय येमतुर्विप्राय येमतुर्विप्राय दीर्घयाशसे विप्राय येमतुर्विप्राय दीर्घयाशसे विप्राय दीर्घयाशसे विप्राय दीर्घयाशसे इति दीर्घयाशसे यो मे यो मे धेनूनां मे यो मे धेनूनां मे धेनूनां मे
धेनूनां शतं वैदादश्विर्शतं धेनूनां शतं वैदादश्विः शतं वैदादश्विर्शतं शतं वैदादश्विर्यथा यथा वैदादश्विर्शतं शतं वैदादश्विर्यथा वैदादश्विर्यथा यथा वैदादश्विर्यथा ददत् यथा वैदादश्विर्यथा ददात् वैदादश्विरिति वैदादश्विः यथा ददत् यथा ददात् दददिति ददात् हरन्त इव मंहना तरन्त इव मंहना तरन्त इवेति तरन्तः इव मंहनेति मंहना